अभिवादने अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। एनडीए इति राष्ट्रीय जनतांत्रिक संघटनस्य संसदीय मण्डलोपवेशनमद्य नरेन्द्र मोदी प्रशासनरचनार्थं प्रस्तूयात् अद्य संकल्पविशेषम्। नीतीशकुमारः जेडीयू इत्यस्य संसदीय मण्डलस्य समुपवेशने सांसदैः समं कुर्यात् विचारं। चिराग पासवानः अपि समाहूतवान्। रामविलासस्य लोकजनशक्ति पार्टी इत्यस्य दलस्य सांसदोपवेशनम्। बेंगलुरु नगरस्य न्यायालये राहुल गान्धेः अद्य स्याद् उपस्थितिः। कर्णाटक भाजपेति दलेन राहुल गान्धिम् आलक्ष्य समाचारपत्रेषु मानहानिकरविज्ञापन प्रकाशनाय प्रकरणम् एकं पञ्जीकृतमासीत्। आरबीआई इत्यस्य अधिशासकः शक्तिकान्तदासः अद्य द्वैमासिकमौद्रिकनीतेः उद्घोषणां कुर्यात्। रेपो रेट् इति निक्षेपमितौ अद्य अथ अन्यासु अपि नीतिगतनिक्षेपमितिषु परिवर्तनसम्भावना परं न्यूना। क्रीडावार्तासु क्रिकेट् क्रीडायाः 20 विश्वचषक प्रतियोगितायां बृहत्तरः अनपेक्षितः च परिणामः समक्षमायातः। सुपर ओवर इति विशेष कन्दुकक्षेपचक्रे संयुक्तराज्यामेरिकादलेन पाकिस्तानदलं पराजितं। तावत् जून मासस्य 9 दिनाङ्के पाकिस्तानदलस्य भारतेन समं भविष्यति साम्मुख्यम्। साम्प्रतं वार्ताः विस्तरेण। 18 संख्याकस्य लोकसभा निर्वाचनस्य परिणामात् परं देशः नूतन प्रशासनस्य संघटनार्थं प्रतीक्षमाणः। एनडीए इति राष्ट्रीय जनतांत्रिक संघटनं बहुमतप्राप्तेः पश्चात् भाजपा इत्येतस्य दलस्य नेतृत्वे प्रशासन संघटनार्थं सर्वतः सिद्धं प्रतिभाति। ह्यः एतस्मिन्नेव क्रमे नवदिल्ल्यां भाजपा इत्येतस्य दलस्य अध्यक्षस्य जेपी नड्डा इत्यस्य गृहे विशेषगोष्ठ्याः आयोजनम् अभवत्, यत्र एतद्दलीयाः वरिष्ठनेतारः अमित शाह, राजनाथ सिंह अथ अन्ये च उपस्थिताः आसन्। तावत् तृतीयक्रमिकस्य मोदी प्रशासनस्य कृते अद्यतनः समयः अपि अतीव महत्त्वपूर्णः सिद्धः स्यात्, यतः अद्य एनडीए इत्येतं संसदीयदलसमूहम् आधृत्य विशिष्टं समुपवेशनम् अनुष्ठितं स्यात्, यत्र नरेन्द्र मोदी संसदीयदलनेतृत्वाय अग्रे कारयिष्यते। ततः च संसदीयदलसमुपवेशनात् परं राष्ट्रपतिं प्रति प्रशासनसङ्घटनार्थं स्वसामर्थ्यं प्रस्तुतं भवेत्। इतः पूर्वं नरेन्द्र मोदिनः समुपस्थित्यां राष्ट्रीय जनतांत्रिक संघटनेन सर्वसम्मत्या एतस्मिन् समुपवेशने संकल्पः ख्यापितः, यः अतीव महात्म्यं भजते। समुपवेशने ख्यापिते संकल्पे निरूपितं गतं यत् मोदिनः नेतृत्वे राष्ट्रीय जनतांत्रिक संघटनपरं प्रशासनं भारतस्य निर्धन कृषक महिला युवजनानां किं वा शोषित वञ्चित पीडित नागरिकाणां च सेवायै प्रतिबद्धमस्ति। भारतस्य रिक्तजातं संरक्ष्य देशस्य सर्वविध विकासार्थं राष्ट्रीय जनतांत्रिक संघटनं भारतस्य प्रतिजनगतं जीवनस्तरं समुन्नेतुं परिष्कारपरं स्वकर्मजातं कुर्वदेव स्यात् इति। ऐषमः लोकसभा निर्वाचनस्य परिणामघोषणानन्तरम् अद्य एनडीए इति राष्ट्रीय जनतांत्रिक संघटनं प्रशासनविरचनार्थम् अधिकारं प्रस्तूयात्। एतस्मिन्नेव क्रमे राष्ट्रीय जनतांत्रिक संघटनस्य सहयोगिदलानाम् उपवेशनानि अपि समारब्धानि सन्ति। तावत् जेडीयू इति दलेन अद्य नवदिल्ल्यां संसदीयदलोपवेशनं समाकारितमस्ति। ध्येयास्पदम् एतत् यत् जेडीयू इति दलेन लोकसभानिर्वाचने 12 आसनेषु जयः प्राप्तः अस्ति। एनडीए इति संघटनस्य महत्त्वपूर्णं तावत् रामविलास पासवान् इत्येतस्य लोकजनशक्ति पार्टी इति संसदीयदलस्य अपि अद्य प्रातः नवदिल्ल्यां मन्त्रणा समाहूता अस्ति। अत्र उपवेशने चिराग पासवानः स्वीय सांसदैः समम् अग्रिमरणनीतिविषये चर्चां कुर्यात्। ध्येयास्पदम् एतत् यत् लोजपा इति रामविलास पासवान् दलेन लोकसभा निर्वाचने 5 आसनेषु जयः अवाप्तः आसीत्।
उद्धव ठाकरे समूहस्य नेता संजय राउत इत्यसौ उक्तवान् यत् यदि यूबीटी इत्यस्य अर्थात् उद्धव दलस्य समर्थनं न स्यात् तदा कांग्रेस इत्येतेन दलेन अपि एतावन्ति आसनानि न अवाप्तानि भवेयुः। तेन उक्तं यत् महाराष्ट्रपरं दलीय संघटनं दृढतरं कार्यं विधास्यति इति। ऐसा लगता नहीं कांग्रेस की सीटें बढ़ी है, उसमें शिवसेना का योगदान है। अगर शिवसेना नहीं होती महाराष्ट्र में, उद्धव ठाकरे नहीं घूमते महाराष्ट्र में, तैयारी नहीं करते, तो ये सीटें आती किसी की भी। मैं कांग्रेस की बात नहीं कर, जहाँ जहाँ कांग्रेस है, जहाँ जहाँ एनसीपी पवार साहब के, हम सब जगह पे प्रचार किया है, सब जगह पे शिवसेना है। हमने ये नहीं कहा कि ये कांग्रेस की सीट है, ये पवार साहब की सीट है। हमने सबसे ज़्यादा काम बारामती में किया है, सबको मालूम है। मैंने खुद 6 बार सभा ली बारामती में, कार्यकर्ताओं के साथ मेरा संवाद रहा। हमारी वहाँ वोट्स है। राष्ट्रीय जनतांत्रिक संघटनस्य संसदीय दलस्य मन्त्रणायाः प्राक् 18 लोकसभायाः सङ्घटनप्रक्रियारम्भम् अवलम्ब्य मुख्यनिर्वाचनायुक्तः गतदिने नवनिर्वाचितसांसदानां व्यापकसूचीं राष्ट्रपतिवर्यायै प्रदत्तवान्। अवधेयास्पदं यत् केन्द्रीयमन्त्रिमण्डलस्य परामर्शान् स्वीकृत्य राष्ट्रपतिवर्या परह्यः अर्थात् बुधवासरे ऐषमः 17 लोकसभायाः निरस्तीकरणाय आदेशं प्रदत्तवती आसीत्। अनुसूचित जाति निगम निधि प्रवञ्चना प्रकरणे कर्णाटकस्य मन्त्रिणः नागेन्द्रस्य त्यागपत्र प्रदानपरम् अभ्यर्थनं काङ्क्षमाणाः भाजपा इत्येतस्य दलस्य नेतारः तत्र बेङ्गलूरुनगरे राजभवनं चल इत्याख्यं मार्गीयम् अभियानं सञ्चालितवन्तः। एतस्मिन् मार्गीये अभियाने भाजपा इत्येतस्य दलस्य नेतारः कार्यकर्तारः च बहुसंख्यायां प्रतिभागं विहितवन्तः। मुख्यमन्त्रिणः सिद्धारमैया इत्यस्य त्यागपत्रेण सह तत्रत्य मन्त्रालयीयं त्यागपत्रमपि भाजपा इत्येतेन दलेन अभ्यर्थितम्, अथ च राज्यपालाय एतत् सम्बद्धं ज्ञापनपत्रमपि प्रदत्तम्। आरबीआई इत्यस्य अधिशासकः शक्तिकान्त दासः अद्य द्वैमासिकमौद्रिकनीतेः उद्घोषणां कुर्यात्। विशेषज्ञानाम् अनुसारं आरबीआई इति संस्थाद्वारा यदि तत्र रेपो रेट् इति निक्षेपमितौ न कथमपि परिवर्तनस्य सम्भावना अस्ति, यतोहि मुद्रास्फीतिविषयः साम्प्रतमपि चिन्ताकुलः विषयः अस्ति। अवधेयास्पदं यत् भारतीय रिजर्व् बैंक इत्येतेन गतवर्षस्य फेब्रुवरी मासतः साम्प्रतं यावत् रेपो रेट् इत्यस्य मितिः यथावस्थम् अर्थात् 6.5% एव स्थापिता अस्ति। इत्थमनुक्रमं सप्तधा एषा यथावस्थं स्थापितं गता अस्ति। कांग्रेस दलस्य नेता राहुल गान्धी अद्य बेङ्गलूरुनगरस्थे एकस्मिन् न्यायालये मानहानि प्रकरणे उपस्थितः स्यात्। कर्णाटक भाजपेति दलेन राहुल गान्धिम् आलक्ष्य समाचारपत्रेषु मानहानिकरविज्ञापनप्रकाशनाय एकं प्रकरणं पञ्जीकृतम् आसीत्। यूरोपीय संघस्य 27 देशेषु ह्यः प्रभृति निर्वाचनं समारब्धम्। एतस्मिन् निर्वाचने प्रथमदिने डच इत्याख्याः मतदातारः मतदानं विहितवन्तः। वस्तुतः जून मासस्य 9 दिनाङ्कं यावत् निर्वाचनम् एतत् सम्पद्येत। वस्तुतः प्रायः 37 कोटिसंख्याकाः जनाः एतदर्थं मतदानं करिष्यन्ति। तावत् एतस्मिन् निर्वाचने मतदातारः आगामिषु 5 वर्षेषु यूरोपीय संसदः 20+ संख्याकान् सदस्यान् चिनुयात्। एतस्मिन् क्रमे यूरोप महाद्वीप मतदातारः मुख्यतः प्रवासनीतिः, दक्षिणपक्षीयोग्रवादिनः, यूक्रेन युद्धं, तस्य परिणामतः वर्धमाना महार्घता इत्येतान् अन्यान् च विषयान् ध्यात्वा स्वमतदानं करिष्यन्ति। वस्तुतः यूरोपीय संसत् जगति एकः एव प्रत्यक्षतः निर्वाचिता अन्ताराष्ट्रियसभा अस्ति। मतदातृसंख्यायाः दृष्ट्या भारतात् पश्चात् विश्वे एतद् द्वितीयं बृहत्तमं निर्वाचनमस्ति इति अवधेयास्पदताम् अर्हति। भारतीय पदकन्दुकक्रीडादलस्य नायकः सुनील छेत्री ह्यः अन्तिमवारं भारतीयदलस्य नेतृत्वं कर्तुं क्रीडाक्षेत्रं प्राविशत्। दलस्य क्रीडकाः विजयेन सममेव नायकस्य सौप्रस्थानिकम् अपि समापयितुं सोत्साहं प्रयत्नं विहितवन्तः, परन्तु कुवैतदलविरुद्धं क्रीडिता ह्यस्तनी स्पर्धा विना गोलाङ्कं समत्वे समाप्ता जाता।
अन्ताराष्ट्रिय क्रिकेट परिषदः 20x20 विश्वचषकप्रतियोगितायां बृहत्तरः अनपेक्षितः च परिणामः समक्षं ह्यः आयातः। सुपर ओवर इति विशेषकन्दुकक्षेपचक्रे संयुक्तराज्यामेरिकादलेन पाकिस्तानदलं पराजितं। संयुक्तराज्यामेरिकादलेन तावत् एवं द्वितीयः जयः एतस्यां प्रतियोगितायाम् अर्जितः। अवधेयास्पदमस्ति यत् जून मासस्य 9 दिनाङ्के पाकिस्तानदलस्य भारतेन समं साम्मुख्यं भविष्यति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।